नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं हर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं शरीरं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यं। कृतं वच्मि, सत्यं वच्मि, अवद्वमाम्, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानुजानुविशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचोद्भारतात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्वं चिन्मयः, त्वम् आनन्दमयस्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमीष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नरो नीलो नरः, त्वं चत्वारि आपदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्वं विष्णुस्वं रुद्रस्वम् इन्द्रस्वम् अग्निस्वं वायुस्वं सूर्यस्वं चन्द्रमास्वं ब्रह्मभुर्भुवस्वरं प्रणामिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारकरः अर्धेन्दुलसितं तारेण ऋद्धम्। एतत्तमनस्वरूपं ककारपूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारशान्तरूपं, बिन्दुरुत्तररूपं, नादसन्धानं, सहितासन्धि, सैषा गणेशविद्या, गणपरशिः, विचृद्गायत्री छन्दः, गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे, वक्रतुण्डाय धीमहि, तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुःहस्तं पाशमंशधारणं, रथं च वरदं हस्तैः बिभ्राणं मूषकध्वजं, रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुरिक्ताङ्गं रक्तपुष्पैसूचितं, भक्तानुपम्पिनं देवं जगत्कारणमच्युतम्, आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्परम्। एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः। नमो व्रातपतये, नमो गणपतये, नमः प्रमथपतये। नमस्ते अस्तु लम्बोदराय, एकदन्ताय, विघ्ननाशिने, शिवसुताय, श्रीवरदमूर्तये नमः।